किं वर्णयामि तव देवि महत्त्वमम्ब यद्वेद गीत महिमापि सुरस्रवन्ति संगम स्वयं वितनुते कटके समेत्य साकं त्वया वसति मासमपीह तुंगे यो मानवस्तव जले स्नपनं विधत्ते किं भाग्यमस्य कथयामि मलघ्नि तुंगे मद्रूपमे तु मनुजोयमिति प्रवादम् विष्णुश्वरो कुरुतादि विनाश शून्यम् दुःख संभिन्न सुखदा देवास्तिष्ठन्तु भूरिशः दुःखा संभिन्न सुखदां तुङ्गभद्रां नमाम्यहम् भक्तजन प्रसृतेयम् करुणाधारा विभाति तुङ्गायाः श्रोतो रूपं दधति नात्रजनानां समस्त पापहरा मज्जले स्नपनकर्तृनराणां तुङ्गभद्रमणि शङ्करवाणी सूचनाय भवति करुणार्द्रे तादृशं किल दधात्यभिधानम् तुङ्गे शुभदतरङ्गे मकरतुरङ्गे क्षिनिर्जितकुरङ्गे शृङ्गेरी पुररङ्गे कचधुतभृङ्गे रमस्व हृद्रङ्गे दिग्लोचने परमसुन्दरतुङ्गभद्रा सन्दर्शनेन रहिते रसनाञ्च तान्धिक या स्वादयेन किटिजन्मपयस्तथात्र न स्नाति योऽस्य मनुजस्य धिगस्तु जन्म त्वदीयं तुङ्गे भो बहुमधुरिमाढ्यं यमृतवत् ततः सर्वं जात्या जलममृतशब्दप्रगलितम् त्वदन्यासामम्भः प्रकटसरितां यद्विषनिभम् ततः सर्वं जात्या विषमिति च शब्दे नगदितम् प्रकटसरिता